श्रीहरिस्तोत्रम्। जगज्जालपालं चलत्कण्ठमालं शरच्चन्द्रभालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं। सदाम्भोधिवासं जगत्पुष्पहासं जगत्सन्निवासं सदादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहं। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारं चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहं। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहं। कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्तशूलं भजेऽहं भजेऽहं। समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृतादादकेशं सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेहं भजेऽहं भजेऽहं। सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं महाम्भोधितीरं भजेऽहं भजेऽहं। रमावामभागं तलानग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परीतं गुणौधैरतीतं भजेऽहं भजेऽहं। श्रीविष्णुनामाष्टकम्। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढभक्तिस्तु केशवे। ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। श्रीहरिस्तोत्रम्। जगज्जालपालं चलत्कण्ठमालं शरच्चन्द्रभालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं। सदाम्भोधिवासं जगत्पुष्पहासं जगत्सन्निवासं सदादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहं। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारं चिदानन्दरूपं मनोज्ञस्वरूपं। धृतानेकरूपं भजेऽहं भजेऽहं। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहं। कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्तशूलं भजेऽहं भजेऽहं। समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृतादादकेशं सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठे गेहं भजेऽहं भजेऽहं। सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं महाम्भोधितीरं भजेऽहं भजेऽहं। रमावामभागं तलानग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परीतं गुणौधैरतीतं भजेऽहं भजेऽहं। श्रीविष्णुनामाष्टकम्। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। श्रीहरिस्तोत्रम्। जगज्जालपालं चलत्कण्ठमालं शरच्चन्द्रभालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं। सदाम्भोधिवासं जगत्पुष्पहासं जगत्सन्निवासं सदादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहं। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारं चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहं। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहं। कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्तशूलं भजेऽहं भजेऽहं। समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृतादादकेशं सदा दिव्यदेहं विमुक्ताखिलेऽहं सुवैकुण्ठे गेहं भजेऽहं भजेऽहं। सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं महाम्भोधितीरं भजेऽहं भजेऽहं। रमावामभागं तलानग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परीतं गुणौधैरतीतं भजेऽहं भजेऽहं। श्रीविष्णुनामाष्टकम्। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। श्रीहरिस्तोत्रम्। जगज्जालपालं चलत्कण्ठमालं शरच्चन्द्रभालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं। सदाम्भोधिवासं जगत्पुष्पहासं जगत्सन्निवासं सदादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहं। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारं चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहं। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहं। कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्तशूलं भजेऽहं भजेऽहं। समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृतादादकेशं सदा दिव्यदेहं विमुक्ताखिलेऽहं सुवैकुण्ठे गेहं भजेऽहं भजेऽहं। सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं महाम्भोधितीरं भजेऽहं भजेऽहं। रमावामभागं तलानग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परीतं गुणौधैरतीतं भजेऽहं भजेऽहं। श्रीविष्णुनामाष्टकम्। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। श्रीहरिस्तोत्रम्। जगज्जालपालं चलत्कण्ठमालं शरच्चन्द्रभालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं। सदाम्भोधिवासं जगत्पुष्पहासं जगत्सन्निवासं सदादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहं। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारं चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहं। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहं। कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्तशूलं भजेऽहं भजेऽहं। समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृतादादकेशं सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेहं भजेऽहं भजेऽहं। सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं महाम्भोधितीरं भजेऽहं भजेऽहं। रमावामभागं तलानग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परीतं गुणौधैरतीतं भजेऽहं भजेऽहम्।